गीताजयन्ती दिनं तु अभवतेव। एकादशी दिने मार्गशीर्षमासस्य एकादशी दिने तदनन्तरं गीतामासाचरणम्। अत्र पवै मध्ये प्रोफेसर् गणेश रामकृष्णन् IIT भारतीय प्रौद्योगिकी संस्थानस्य सङ्गणकविभागस्य प्राध्यापकः एव। तस्य नेतृत्वेन अत्र गीताजयन्ती मासाचरण शोभायात्रा अस्ति। इदानीं तद् वयं दर्शयामः। प्रोफेसर् गणेश रामकृष्ण एव ढोलक् मध्ये इदानीं वाद्यं कुर्वन् अस्ति। जनाः इदानीं गीता निःशुल्कपुस्तकवितरणं पुस्तकविक्रयणं सर्वम् अत्र भवति एव। जनानां कृते हरे राम हरे कृष्ण हरे राम हरे कृष्ण इति मन्त्रं गीत्वा एव ते इदानीं शोभायात्रां कुर्वन्तः सन्ति। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।
गीताजयन्ती उत्सवः, अतः एव पवै मध्ये अद्य विशेषकार्यक्रमः अस्ति। प्रोफेसर् गणेश रामकृष्णन् IIT बाम्बे सङ्गणकविभागस्य प्राध्यापकः एव, तस्य नेतृत्वेन अत्र कार्यक्रमः अस्ति अद्य।